ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यङ् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे आदौ तावत् यङ् प्रत्ययविधायकं सूत्रम् अस्माभिः पठितं। धातोरेकाचो हलादेः क्रियासमविहारे यङ्। तत्र सूत्रस्य अर्थस्य सम्यक्तया बोधः भवतु इत्येतदर्थं सूत्रे आगतः क्रियासमभिहार इति शब्दः तस्य कोऽर्थः तत्र ग्रन्थे एव उक्तं। पौनः पुण्यं भृशार्थश्च क्रियासमभिहारः तस्मिन् द्योत्ये यङ् स्यात् इति। ततः आद्यः भू इति धातुः अस्माभिः स्वीकृतः। तत्र गुणो यङ्लुकोः इति सूत्रम् अग्रे पठितं। सूत्रस्य अर्थः दृष्टः यत् अभ्यासस्य गुणः स्यात् यङि यङ्लुकि च इति। ततः सनाद्यन्ताधातवः इत्यनेन धातुत्वात् लडादयः भवन्ति, नाम यङन्तस्य धातुत्वं भवति। ङिदन्तत्वात् आत्मनेपदम् इति च तत्र उक्तं। पुनः उदाहृतं पुनः पुनः अतिशयेन वा भवति बोभूयते इति। लिटः बोभूयाञ्चक्रे, लुङः अबोभूयिष्ट इति कानिचन रूपाणि मूले दत्तानि। अन्यानि चापि रूपाणि सर्वाणि अस्माभिः अत्र साधितानि। ततः धातोः इति किमर्थमुक्तं, धातोः इति किम् इति पृष्टे सति आर्धधातुकत्वं यथा स्यात् इति तत्र सूत्रार्थः एतेन सूत्रेण विहितस्य यङः आर्धधातुकत्वं यथा स्यात् तस्य फलं तु तेन ब्रुवोवचिः इत्यादि, ब्रुवोवचिः वेयवैः इत्यादिः सिद्ध्यति इति तत्र उक्तं। वेयवैः इति तु व्याख्यात्रा उक्तं, मूले तु ब्रुवोवचिः इत्येव उक्तं। ततः एकाचः इति कुतः उच्यते, अनेकाच यदि धातुः तर्हि यङ् न भवति, तत्र वाक्यमेव भवति। यथा पुनः पुनः जागर्ति, जागर्ति इत्यत्र जागृ निद्राक्षये इति, जागृ इति ऋकारान्तः अनेकाच धातुः अतः। ततः हलादेः किं भृशम् ईक्षते, अत्र ईक्ष दर्शने धातुः हलादिर्नास्ति, अतः प्रत्ययो न भवति। भृशं शोभते रोचते इत्यत्र यङ् न भवति इति भाष्ये उच्यते इति कथितम्। ततः पौनः पुण्ये तु स्यादेव, नाम भृशार्थे शुभरुचे आभ्यां न भवति, पौनः पुण्यार्थे तु भवत्येव, अतः रोरुच्यते शोशुभ्यते इत्यादीनि रूपाणि तु भवन्त्येव। ततः वार्तिकम् एकं पठितम् अस्माभिः, सूचिसूत्रि मूत्र्यच्यर्तिशूर्णोतिभ्यो यङ् वाच्यः इति। एषु केचन धातवः अनेकाचः, केचन च अजादयः। अतः एभ्योऽपि यङ् वाच्यः वक्तव्यः, प्रयोगानुसारम् अयं यङ् दृश्यते, अतः अयं यङ् एतेभ्योऽपि वाच्यः इत्युक्तं। तत्र उक्तम् आद्यास्त्रयश्चुरादौ अदन्ताः सोसूच्यते सोसूत्र्यते
अनेकाच्कत्वेन अशोपदेशत्वात् षत्वन्न इति सूची इति धातोः विषये उक्तम्। सूत्री इत्यत्रापि उक्तम्, इत्येतस्य विषये अपि इदमुक्तं। तदनन्तरम् आर्धधातुके हलः परस्य यशब्दस्य लोपार्थं सूत्रं पठितं। यस्य हलः, यस्य इति सङ्घातग्रहणं वर्तते इत्युक्तं, नाम यकाराकारसङ्घातरूपं तत्र वर्तते इत्युक्तं। ततः हलः परस्य यशब्दस्य लोपः स्यात् आर्धधातुके इति अस्य सूत्रस्य अर्थः दृष्टः। आदेः परस्य अधोलोपः इत्यादि इति सूत्रद्वयस्य प्रवृत्या यकाराकारसङ्घातरूपस्य सर्वात्मना लोपे सति सोसूचाञ्चक्रे इत्यादि निरूपाणि तत्र अस्माभिः साधितानि। ततः सोसूचाञ्चक्रे सोसूचिता सोसूत्रिता नाम सूत्रा मूत्रा एतेषां धातूनाम् अस्माभिः सर्वाणि अपि रूपाणि गते पाठे पठितानि क्रमशः। एतावान् विशेषः गते पाठे अस्मत्क्रमे प्रवृत्तः। अयं प्रथमः पाठः यङ् प्रकरणस्य अस्मत्क्रमे प्रवृत्तोऽभूत्। अधुना तावत् यङ् प्रकरणस्यास्य तत्र द्वितीयः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र वस्तुतः अटधातोः विषये अग्रे पठनीयं वर्तते, परन्तु वार्तिकं यदारब्धं यङ् विधायकं सूचिसूत्रिमूत्र्यत्यर्त्यशूर्णोतिभ्यो यङ् वाच्यः, तत्र ये अजादयः पठिताः वर्तन्ते तेषु यः अट् तस्य क्रमः पुरतः उपस्थितः वर्तते। अतः तद्विषये उपयोगी सूत्रम् इदानीम् अग्रे पठिष्यते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्, ताः अपि एकवारं पठित्वा एव अग्रे गच्छामः। अतो लोप इति यकाराकारसङ्घाते यकारस्य लोपे सति परिशिष्टस्य अकारस्य अतो लोपः इत्यर्थः। ननु मास्तु सङ्घातग्रहणं यकारस्यैवात्र लोपो विधीयताम्। अतो लोपे सति इष्टसिद्धिरिति चेत् न ईर्ष्यधातोस्त्रिचि इति ईर्षितेत्यत्र यकारलोपनिवृत्त्यर्थत्वादित्यलम्। सम्यक्, अस्तु। इदानीं किं कथयति व्याख्याता अग्रे पश्यामः। कथयति आटाधातोः यङि तन्नाम तत्र सूचिसूत्रि इत्यादि वार्तिकेन यङ् भवति। अजादेर्द्वितीयस्य का स्थितिः जायते? अट् य अजादेर्द्वितीयस्य इति त्य इत्यस्य द्वित्वे तर्हि का स्थितिः जाता? अट्यट्य हलादिशेषेण अभ्यासे यकारनिवृत्तौ अट ट्य इति भवति। ततः लट् ता शपु एत्वादिकं कृत्वा अटाट्य ते शपा गच्छति, अतो गुणे पररूपे सति अटाट्य ते इति लब्धं। कथयति इति स्थिते सूत्रं तत्र अग्रे उच्यमानं वर्तते। दीर्घोकितः इत्यस्ति। सूत्रे दीर्घः
इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। अकितः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति। तत्र कथयति अभ्यासस्येति मूले सूत्रार्थः कृतः खलु। अकितः अभ्यासस्य दीर्घस्यात् यङि यङ् लुकि च इति व्याख्याता कथयति। अभ्यासस्य इति अत्र लोपोऽभ्यासस्य इत्यतस्तदनुवृत्तेरिति भावः। नाम सूत्रार्थे अभ्यासस्य इति यद् दृश्यते तद् अत्र लोपोऽभ्यासस्य इत्येतस्मादनुवृत्तम् इति भावः। यङि यङ् लुकि चेति गुणो यङ् लुकोः इत्यतस्तदनुवृत्तेरिति भावः। सम्यक्। अग्रे कथयति अकित इत्यस्य तु यञ्यम्यन्ते यञ्यम्यते इत्यादौ प्रयोजनं वक्ष्यते। तदा अग्रे ज्ञास्यते। तत्र नुगागमः भवति अभ्यासस्य खलु। न कित् यस्य सः अकित् तस्य अकितः कस्य विशेषणं भवति? अनुवृत्तस्य अभ्यासस्य इत्येतस्य विशेषणं भवति। अत एव अकितः अभ्यासस्य इत्युक्तं। नाम यः अभ्यासः कित् नास्ति अथवा अकित् अस्ति तस्य दीर्घः भवति यङि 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 यङ् लुकि च इति तत्र उक्तम्। सम्यक्। ततः अग्रे कथयति ऋधातोः नैव अग्रे तु भिन्नः विषयः। अग्रे तु अट्यर्ति अर्ति ऋधातोः विषये विशेषः वक्ष्यते। अस्तु तर्हि अस्माकं सविधे अभ्यासः कः अस्ति? टा तस्य दीर्घः दीर्घश्रवणात् प्रकृते अचश्च इति परिभाषा उपतिष्ठते। अतः अटाट्यते इति रूपं सिद्धं भवति। समीचीनम्। अत्र वयम् अन्यानि अपि सर्वाणि रूपाणि वदिष्यामः। तत्र लट्लकारे अटाट्यते अटाट्येते अटाट्यन्ते अटाट्यसे अटाट्येथे अटाट्यध्वे अटाट्ये अटाट्यावहे अटाट्यामहे। लिटि अटा एवं लिटि तत्र अटाटाञ्चक्रे यस्य हलः एवं खलु अतो लोपः इत्यादिकं सर्वं रोरुचाञ्चक्रे इतिवत् अवगन्तव्यं। सम्यक्। अतः क्रीडिटि अटाटाञ्चक्रे अटाटाञ्चक्राथे अटाटाञ्चक्रिरे अटाटाञ्चकृषे अटाटाञ्चक्राथे अटाटाञ्चकृड्वे अटाटाञ्चक्रे अटाटाञ्चकृवहे अटाटाञ्चकृमहे। भुविलिटि अटाटां बभूव अटाटां बभूवतुः अटाटां बभूवुः अटाटां बभूविध अटाटां बभूवथुः अटाटां बभूव अटाटां बभूव अटाटां बभूविव अटाटां बभूविम। असिलिटि अटाटामास अटाटामासतुः अटाटामासुः अटाटामासिथ अटाटामासथुः अटाटामास अटाटामास अटाटामासिव अटाटामासिम। एवमेव यस्य हलः इति आर्धधातुके लकारे सर्वत्र द्रष्टव्यः। इतरत्र तु यङः श्रवणं भविष्यत्येव। लुटि अटाटिता अटाटितारौ अटाटितारः अटाटितासे अटाटितासाथे अटाटिताध्वे अटाटिताहे अटाटितास्वहे अटाटितास्महे। लृटि अटाटिष्यते अटाटिष्येते अटाटिष्यन्ते अटाटिष्यसे अटाटिष्येथे अटाटिष्यध्वे अटाटिष्ये अटाटिष्यावहे अटाटिष्यामहे। ततः लोटि अटाट्यताम् अटाट्येताम् अटाट्यन्ताम्
अटाट्यस्व अटाट्येथाम् अटाट्यध्वम् अटाट्यै अटाट्यावहै अटाट्यामहै। ततः लङि अटाट्यता अटाट्येताम् अटाट्यन्त अटाट्यथाः अटाट्येथाम् अटाट्यध्वम् अटाट्ये अटाट्यावहि अटाट्यामहि। विधिलिङि अटाट्येता अटाट्येयाताम् अटाट्येरन् अटाट्येथाः अटाट्येयाथाम् अटाट्येध्वम् अटाट्येया अटाट्येवहि अटाट्येमहि। आशीर्लिङि अटाटिशीष्ट अटाटिशीयास्ताम् अटाटिशीरन् अटाटिशीष्ठाः अटाटिशीयास्थाम् अटाटिशीध्वम् अटाटिशीय अटाटिशीवहि अटाटिशीमहि इति आशीर्लिङि रूपाणि। लुङि अटाटिष्ट अटाटिशाताम् अटाटिशत अटाटिष्ठाः अटाटिशाथाम् अटाटिध्वम् अटाटिषि अटाटिष्वहि अटाटिष्महि। लृङि आटाटिष्यत आटाटिष्येताम् नैव मया लुङि सम्यक् उक्तानि खलु। आटाटिष्ट मया आडागमः न कृतः, पुनः वदामि। आटाटिष्ट आटाटिशाताम् आटाटिशत आटाटिष्ठाः आटाटिशाथाम् आटाटिध्वम् आटाटिषि आटाटिष्वहि आटाटिष्महि। ततः लृङि आटाटिष्यत आटाटिष्येताम् आटाटिष्यन्त आटाटिष्यथाः आटाटिष्येथाम् आटाटिष्यध्वम् आटाटिष्ये आटाटिष्यावहि आटाटिष्यामहि इति इमानि रूपाणि भवन्ति। समीचीनम्। वार्तिके अटधातोः विषये अपि विशेषः दृष्टः। अग्रे तत्र स्थिपानिर्देशः ऋ गतौ इति धातोः कृतः अस्ति खलु। अर्ति इति तद्धातुसम्बद्धः विशेषः अधुना द्रष्टव्यः वर्तते। तत्र कथयति अग्रे ऋ धातोः यङि कृते व्याख्याता कथयति ऋ य इति जायते खलु। ङित्वात् गुणनिषेधे गुणनिषेधे प्राप्ते नाम गुणः अपेक्षितः। यतोहि अरार्यते इत्यादीनि रूपाणि अपेक्षितानि सन्ति। तानि च गुणं विना अशक्यानि लब्धुम् अथवा गुणं विना न शक्यन्ते साधयितुम्। अतः तत्रोच्यते ङित्वात् गुणनिषेधे प्राप्ते सूत्रमारभ्यते नाम गुणार्थं सूत्रमारभ्यते। यङि च इति अस्ति। तत्र यङि इति सप्तम्यन्तं पदं भवति, च इति अव्ययपदं भवति। तत्र व्याख्याता कथयति गुणोर्तिसंयोगाद्योः इति सूत्रम् अनुवर्तते। समग्रमपि सूत्रम् अत्र आगच्छति। सप्तमाध्यायस्थमिदं सूत्रं भवति। ततः रीङ् ऋतः इत्यस्मात् ऋत इति च तदाह अर्तेरित्यादिना सूत्रार्थः द्रष्टव्यः। अर्तेः संयोगादेश्च ऋतः नाम ऋ इति धातुः तादृशश्च यः धातुः यस्य अन्ते संयोगः भवति, नैव यस्य आदौ संयोगः भवति, संयोगादेश्च ऋतः। तादृशः ऋकारः यस्य आदौ यः ऋकारः संयोगादिः भवति। गुणः स्यात् यङि यङ्लुकि च, तस्य गुणः भवति कदा, यदा यङ् परतः भवति अथवा यङ्लुक् परतः भवति तदा।
एवं खलु इति। एवं तर्हि ऋ या इत्यवस्थायाम् अर् या इति जायेत किल, कथयति तथा च ऋ य इति स्थिते, व्याख्यातारं पश्यन्तु, ऋ य इति स्थिते ऋकारस्य गुणे अकारे रपरत्वे अऋ य इति स्थिते नन्द्राः संयोगादयः इति रेफस्य द्वित्वनिषेधे य इत्यस्य द्वित्वे का स्थितिः जाता, अर् य य। एवं खलु अर् एकक्षणम् अर् य इति कथयति खलु, नन्द्राः संयोगे रेफस्य द्वित्वं, नाम रेफस्य द्वित्वं न भवति सम्यक्, य इत्यस्य द्वित्वे अर् य य कथयति दीर्घोकितः इति अभ्यासदीर्घे अर् या यते नाम अर्यायते इति रूपं स्यात् खलु इति प्राप्ते आह किमाह यकारपररेफस्य इति। एवं खलु कथयति यकारपररेफस्य न द्वित्वनिषेधः। यकारः वर्तते परः यस्मात् तादृशस्य रेफस्य नन्द्रासंयोगादयः इत्यनेन उच्यमानः द्वित्वनिषेधः न भवति। एवं खलु कुतः एवमुच्यते, अरार्यते इति भाष्योदाहरणात्, व्याख्याता कथयति भाष्योदाहरणात् इति धातोरेकाचो इति सूत्रे इति शेषः, नाम तस्मिन् भाष्ये अरार्यते इति प्रयोगः कृतः वर्तते। तर्हि अरार्यते इति तु तदैव सिद्ध्येत यदि रसहितस्य य इत्येतस्य द्वित्वं स्यात्, र्य र्य खलु। तर्हि तथा द्वित्वं सति अर्य र्य अरार्य दीर्घोकितः कितः अरार्य, ततः विभक्तिकार्यं कृत्वा नाम दिवादिकं कृत्वा अरार्य इति अयं सन्नन्तः प्रयोगः अत्र क्षन्तव्यः, ञङन्तः धातुः अत्र उपलब्धः भवति अरार्य इति खलु। अत एव यकारपररेफस्य न द्वित्वनिषेधः, द्वित्वनिषेधो न भवति अरार्य इति भाष्योदाहरणात्, अन्यथा भाष्ये यदुदाहरणमुक्तं तद् व्यर्थं खलु स्यात् वा न वा। अतः प्रकृते लटि नाम व्यर्थः सत् भाष्यप्रयोगः एव ज्ञापकः भवति अत्र, यत् रेफस्य द्वित्वं नाम द्वित्वसहितस्य अत्र रेफसहितस्य अत्र द्वित्वं भवति एकाचसमुदायस्य प्रथमस्य इति भावः। ततः प्रकृते तु अजादिः खलु, अतः अजादेर्द्वितीयस्य एवं सः नियमः स्मर्तव्यः भवति। तत्र रेफस्यापि अन्तर्भावः क्रियते, अतः अरार्यते इति रूपं लभ्यते, तस्य लटि रूपाणि वयं वदामः। अरार्यते अरार्येते अरार्यन्ते अरार्यसे अरार्येथे अरार्यध्वे अरार्ये अरार्यावहे अरार्यामहे। ततः लिटि तत्र अराराञ्चक्रे, यतोहि अत्रापि अरार्य व्यञ्जनात् परतः वर्तते यकारः, अतः अराराञ्चक्रे अराराञ्चक्राते अराराञ्चक्रिरे अराराञ्चक्रिषे अराराञ्चक्राथे अराराञ्चक्रिड्ढे अराराञ्चक्रे अराराञ्चक्रिवहे अराराञ्चक्रिमहे। एवं खलु। ततः भुवि लिटि अरारां बभूव अरारां बभूवतुः अरारां बभूवुः अरारां बभूविथ अरारां बभूवथुः अरारां बभूव अरारां बभूव अरारां बभूविव अरारां बभूविम। असि लिटि अरारामास अरारामासतुः अरारामासुः अरारामासिथ अरारामासथुः अरारामास
अरारामास अरारामासिव अरारामासीम लुटि अरारिता अरारितारो अरारितारः अरारितासि अरारितास्थः अरारितास्था अरारिता अनेव पुनः वदामि मध्य आत्मनेपदे एव खलु अरारितासे अरारितासाथे अरारिताद्वहे अरारिताहे अरारितास्वहे अरारितास्महे ततः अग्रे लृट् लकारः भवति तस्य अरारिष्यते अरारिष्येते अरारिष्यन्ते अरारिष्यसे अरारिष्येथे अरारिष्यद्भे अरारिष्ये अरारिष्यावहे अरारिष्यामहे तदनन्तरं लोट् अरार्यताम् अरार्येताम् अरार्यन्ताम् अरार्यस्व अरार्येथाम् अरार्यध्वम् अरार्ये अरार्यावहि अरार्यामहि लङ्लकारः आरार्यत आरार्येताम् आरार्यन्त आरार्यथाः आरार्येथाम् आरार्यध्वम् आरार्ये आरार्यावहि आरार्यामहि विधिङ्लकारे अरार्येत अरार्येयाताम् अरार्येरन् अरार्येथाः अरार्येयाथाम् अरार्येध्वम् अरार्येया अरार्येवहि अरार्येमहि आशीलिङ्गि अरारिशीष्ट अरारिशीयास्ताम् अरारिशीरन् अरारिशीष्ठाः अरारिशीयास्थाम् अरारिशीढ्वम् अरारिशीय अरारिशीवहि अरारिशीमहि लुङि तत्र आररिष्ट आरारिष्ट आरारिषाताम् आरारिषुः आरारिषः आरारिषतम् आरारिषत आरारिषाणि आरारिषाव आरारिषाम लृङि आरारिष्यत आरारिष्येताम् आरारिष्यन्त आरारिष्यथाः आरारिष्येथाम् आरारिष्यध्वम् आरारिष्ये आरारिष्यावहि आरारिष्यामहि इति इमानि अत्र यङन्तरूपाणि यङन्तरूपेषु च भेदः अपि च वैशिष्ट्यम् अस्माभिः दृष्टम् ततः अग्रे कथयति ग्रन्थकारः भाष्योदाहरणादिति मूले उक्तमस्ति खलु भाष्योदाहरणात् धातोरेकाचो हरादेः क्रियासमव्यवहारे यङ् इति सूत्रे इति कैयटः क्षन्तव्यः इति सूत्रे इति शेषः नाम तस्मिन् सूत्रे इदम् उच्यते खलु भाष्ये अपि एतत् सूत्रभाष्ये उच्यते इति भावः अग्रे किम् अरारिता यस्य हलः इति यकारलोपः उक्तमेव खलु अस्माभिः अस्य रूपाणि अग्रे अस्ति अशाशितेति तत्र मूले क्रियापदं प्रदत्तमस्ति खलु अशाशिता इति अत्र तु नदराः न वर्तन्ते नन्द्राः इति वा अतः तादृशः क्लेशः अथवा पठितः स्नेहः तत्र स्मर्तव्यः इति सद्यः नास्ति एवं कथयति अशाशितेति कथयति व्याख्यातः अशधातोर्यङि ष्य इत्यस्य द्वित्वे अशधातु परतः ष्य इति यदि भवेत् क्व अश् इत्यत्र अश् य श इत्यस्य द्वित्वे हरादिशेषेण अभ्यासे सम्यक् यकारनिवृत्तौ दीर्घोकितः इति दीर्घे यस्य हलः इति यकारलोपः एवं खलु इति एवं रूपसिद्धिः जायते अशाशिता इति दीर्घोकितः यस्य हलः इत्यादिकं सर्वं पूर्वं पठितम् अस्ति अतः अत्र रूपाणि किञ्चित् पुनः भेदं प्राप्नुवन्ति नाम ततः पूर्वं
अभ्यासस्य श्रवणे सति नाम तत्र अभ्यासात् पूर्वमेव यः नियमः तत्र प्रवर्तते नन्द्रासंयोगादयः तस्य नियमस्य भानं तत्र जायते। साक्षादेव ते वर्णाः तत्र दृश्यन्ते खलु। अतः अस्तु, अत्र तावत् आम् रूपाणि वक्तव्यानि सन्ति। यद्यपि अत्र मूले तावत् अरारिता इतिवत् अशासिता इति लुटः एव रूपं दृश्यमानं वर्तते, परन्तु वयं तु सर्वाणि अपि रूपाणि अत्रत्यानि वदामः, आदौ लटि वदामः। तत्र लटि अशास्यते, अशास्येते, अशास्यन्ते, अशास्यसे, अशास्येथे, अशास्यध्वे, अशास्ये, अशास्यावहे, अशास्यामहे। लिटि तत्रापि क्रीलिटि, अशासाञ्चक्रे, अशासाञ्चक्राते, अशासाञ्चक्रिरे, अशासाञ्चक्रिषे, अशासाञ्चक्राथे, अशासाञ्चक्रिड्वे, अशासाञ्चक्रे, अशासाञ्चक्रिवहे, अशासाञ्चक्रिमहे। भुवि अशासां बभूव, अशासां बभूवतुः, अशासां बभूवुः, अशासां बभूविथ, अशासां बभूवथुः, अशासां बभूव, अशासां बभूव, अशासां बभूविव, अशासां बभूविम। असिलिटि अशासामासा, अशासामासतुः, अशासामासुः, अशासामासिथ, अशासामासथुः, अशासामास, अशासामासा, अशासामासिव, अशासामासिम। अधुना अग्रे लुट् भवति, यस्य रूपं मूले दृश्यते एकम्। अशासिता इति रूपाणि वदामः। अशासिता, अशासितारौ, अशासितारः, अशासितासे, अशासितासाथे, अशासिताध्वे, अशासिताहे, अशासितास्वहे, अशासितास्महे। ततः लृटि अशाशिष्यते, अशाशिष्येते, अशाशिष्यन्ते, अशाशिष्यसे, अशाशिष्येथे, अशाशिष्यध्वे, अशाशिष्ये, अशाशिष्यावहे, अशाशिष्यामहे। ततः लोटे अशास्यताम्, अशास्येताम्, अशास्यन्ताम्, अशास्यस्व, अशास्येथाम्, अशास्यध्वम्, अशास्ये, अशास्यावहै, नैव अशास्यै, अशास्यावहै, अशास्यामहै। ततः लुङि आर्जादिनाम् आटश्च इति कृत्वा आशास्यता, आशास्येताम्, आशास्यन्ता, आशास्यथाः, आशास्येथाम्, आशास्यध्वम्, आशास्ये, आशास्यावहि, आशास्यामहि। विधिलिङि अशास्येता, अशास्येयाताम्, अशास्येरन्, अशास्येथाः, अशास्येयाथाम्, अशास्येध्वम्, अशास्येया, अशास्येवहि, अशास्येमहि। ततः लुङ्लकारः भवति। अशाशिशिष्ट, अशाशिष्यास्ताम्, अशाशिषीरन्, अशाशिषीष्ठाः, अशाशिष्यास्थाम्, अशाशिषीध्वम्, अशाशिषीय, अशाशिषीवहि, अशाशिषीमहि। इति आश्लिङ्लकारे। लुङि आशाशिष्ट, आशाशिषाताम्, आशाशिषत, आशाशिष्ठाः, आशाशिषाथाम्, आशाशिध्वम्, आशाशिषि, आशाशिष्वहि, आशाशिष्महि। लृङ्लकारे आशाशिष्यात्, आशाशिष्यास्ताम्, आशाशिष्यासुः, आशाशिष्याः, आशाशिष्यास्तम्, आशाशिष्यास्त, आशाशिष्यासम्, आशाशिष्यास्व, आशाशिष्यास्म इति इमानि अत्र रूपाणि भवन्ति। वार्तिके अग्रिमः धातुः भवति ऊर्णोतिः इत्युक्तं खलु, अर्थात् ऊर्णूय आच्छादने आदादिकः। सम्यक्। तत्र
प्रकृतवार्तिकद्वारा यङ् प्रत्ययः भवति। ऊर्णु य ऊर्णुय इति खलु धातुः। ऊर्णुय व्याख्याता कथयति ऊर्णोनुयते इति कथयति। ऊर्णुय इति स्थिते नन्द्राः संयोगादयः इति नु इत्यस्य द्वित्वे हलादिशेषे अभ्यासगुणे अकृत्सार्धातुकयोर्दीर्घे इति दीर्घः। एवं खलु। तर्हि ओर्णुनुय इति धातुः भवति। अकृत्सार्वधातुकयोर्दीर्घः। एवं खलु। नाम नु नाम अभ्यासोत्तरखण्डस्य नु इत्येतस्य दीर्घः भवति इति भावः। ऊर्णोनुय इति धातुः सिद्धो भवति। मूले ऊर्णोनुयते इति रूपमेकं प्रदत्तं दृश्यते। अत्र यस्य हलः इत्यस्य प्रवृत्तिः न सम्भवति, यतो हि प्रकृते हलः परतः य इति नास्ति। समीचीनम्। अस्तु, रूपाणि वदामः। लटि ऊर्णो नूयते, ऊर्णो नूयेते, ऊर्णो नूयन्ते, ऊर्णो नूयसे, ऊर्णो नूयेथे, ऊर्णो नूयध्वे, ऊर्णो नूये, ऊर्णो नूयावहे, ऊर्णो नूयामहे। एवं खलु। लिट्लकारे तत्रापि क्रीलिटि ऊर्णो नूयां चक्रे, ऊर्णो नूयां चक्राते, ऊर्णो नूयां चक्रिरे, ऊर्णो नूयां चकृषे, ऊर्णो नूयां चक्राथे, ऊर्णो नूयां चकृड्वे, ऊर्णो नूयां चक्रे, ऊर्णो नूयां चक्रिवहे, ऊर्णो नूयां चक्रमहे। ततः भुविलिटि ऊर्णो नूयां बभूव, ऊर्णो नूयां बभूवतुः, ऊर्णो नूयां बभूवुः, ऊर्णो नूयां बभूविध, ऊर्णो नूयां बभूवथुः, ऊर्णो नूयां बभूव, ऊर्णो नूयां बभूव, ऊर्णो नूयां बभूविव, ऊर्णो नूयां बभूविम। असिलिटि ऊर्णो नूयामास, ऊर्णो नूयामासतुः, ऊर्णो नूयामासुः, ऊर्णो नूयामासिथ, ऊर्णो नूयामासथुः, ऊर्णो नूयामास, ऊर्णो नूयामास, ऊर्णो नूयामासिव, ऊर्णो नूयामासिम। ततः लुट्लकारे ऊर्णो नूयिता, ऊर्णो नूयितारो, ऊर्णो नूयितारः, ऊर्णो नूयितासि, नैव ऊर्णो नूयितासे, ऊर्णो नूयितासाथे, ऊर्णो नूयिताध्वे, ऊर्णो नूयिताहे, ऊर्णो नूयितास्वहे, ऊर्णो नूयितास्महे। लृटि ऊर्णो नूयिष्यते, ऊर्णो नूयिष्येते, ऊर्णो नूयिष्यन्ते, ऊर्णो नूयिष्यसे, ऊर्णो नूयिष्येथे, ऊर्णो नूयिष्यध्वे, ऊर्णो नूयिष्ये, ऊर्णो नूयिष्यावहे, ऊर्णो नूयिष्यामहे। लोटि ऊर्णो नूयताम्, ऊर्णो नूयेताम्, ऊर्णो नूयन्ताम्, ऊर्णो नूयस्व, ऊर्णो नूयेथाम्, ऊर्णो नूयध्वम्, ऊर्णो नूयै, ऊर्णो नूयावहै, ऊर्णो नूयामहै। लङि आडजादिनाम् आटश्चति स्मर्तव्यम्। और्णो नूयत, और्णो नूयेताम्, और्णो नूयन्त, और्णो नूयथाः, और्णो नूयेथाम्, और्णो नूयध्वम्, और्णो नूयै, और्णो नूयावहै, और्णो नूयामहै। विधिलिङि ऊर्णो नूयेत, ऊर्णो नूयेयाताम्, ऊर्णो नूयेरन्, ऊर्णो नूयेथाः, ऊर्णो नूयेयाथाम्, ऊर्णो नूयेध्वम्, ऊर्णो नूयेय, ऊर्णो नूयेवहि, ऊर्णो नूयेमहि। आशीर्लिङि ऊर्णो नूयीषीष्ट, ऊर्णो नूयीषीयास्ताम्, ऊर्णो नूयीषीरन्, ऊर्णो नूयीषीष्ठाः, ऊर्णो नूयीषीयास्थाम्, ऊर्णो नूयीषीढ्वम्, ऊर्णो नूयीषीय, ऊर्णो नूयीषीवहि, ऊर्णो नूयीषीमहि। लुङि और्णो नूयिष्ट, और्णो
नु ईशाताम् औरुणो नु ईषत औरुणो नु ईष्ठाः औरुणो नु ईशाथाम् औरुणो नु ईढ्वम् औरुणो नु ईषि औरुणो नु ईष्वहि औरुणो नु ईष्महि लृङ्लकारे औरुणो नु ईष्यत औरुणो नु ईष्येताम् औरुणो नु ईष्यत औरुणो नु ईष्यन्त औरुणो नु ईष्यथाः औरुणो नु ईष्येथाम् औरुणो नु ईष्यध्वम् औरुणो नु ईष्ये औरुणो नु ईष्यावहि औरुणो नु ईष्यामहि इति इमानि अत्र उदाहरणानि भवन्ति। एवञ्च ऊर्णून्य इति धातुना सह सूचि सूत्रि मूत्र्यत्यर्चिशूर्णोदिभ्यो यङ्वाच्यः इति वार्तिकगतः विषयः अपि सम्पन्नः अभूत्। इदानीम् अग्रे तत्र एकं भिन्नं यङन्तं क्रियापदं मूले दृश्यते बेभिद्यते इति। तत्र कश्चन विशेषः अस्ति। कथयति भिद य इति स्थिते नाम भिदिर् इति विदारणार्थकः धातुः पूर्वं श्नुम्बिकरणे पठितः खलु। बेभिद्यते बेभिद्येते बेभिद्यन्ते भिनत्ति भिनत्तः इति भिनत्ति भिनत्तः इत्यादीनि रूपाणि पठितानि खलु। तत्र कथयति भिद् या नाम यङ् भवति क्रियासमभिहारार्थे भिद् इत्यस्य द्वित्वे भिद्विदया हलादिशेषे अभ्यासगुणः भेभिदया बेभिदया बेभिद्या इति जायते एवं खलु। बेभिद्यते इति रूपमपि मूले दत्तमस्ति। तत्र कथयति तत्र प्रायः लुटि अग्रे विशेषः उच्यमानः अस्ति। लटः तु रूपाणि अत्र वदामः। बेभिद्यते बेभिद्येते बेभिद्यन्ते बेभिद्यसे बेभिद्येथे बेभिद्यध्वे बेभिद्ये बेभिद्यावहे बेभिद्यामहे। समीचीनम्। इदानीम् अत्र लिटि अपि रूपाणि कथयामः। ततः पूर्वं लुटि यः विशेषः उक्तः वर्तते तं पश्यामः। सः विशेषः प्रायः लिटि अपि अन्तर्भवति। बेभिधान् चक्रे इत्यादीनि रूपाणि अग्रे अस्माभिः वक्तव्यानि सन्ति। व्याख्याता कथयति ननु बेभिद्य इति ण्यन्तात् लुटितासि इति यलोपे नैव अयं लुटि एव एतं विशेषं द्रक्ष्यामः वयम्। आदौ तावत् रूपाणि वदामः। तत्र बेभिद्य दकारात् परतः यकारः वर्तते नाम हलः परः यकारः वर्तते। अतः यस्य हलः इत्यादि व्यवस्था समर्थव्या। लिटि तत्र विक्रीन् लिटि बेभिदान् चक्रे बेभिदान् चक्राते बेभिदान् चक्रिरे बेभिदान् चक्रिषे बेभिदान् चक्राथे बेभिदान् चक्रिड्वे बेभिदान् चक्रे बेभिदान् चक्रिवहे बेभिदान् चक्रिमहे भुविलिटि बेभिदां बभूव बेभिदां बभूवतुः बेभिदां बभूवुः बेभिदां बभूविथ बेभिदां बभूवथुः बेभिदां बभूव बेभिदां बभूव बेभिदां बभूविव बेभिदां बभूविम असिलिटि बेभिदामास बेभिदामासत्तुः बेभिदामासुः बेभिदामासिथ बेभिदामासथुः बेभिदामास बेभिदामास बेभिदामासिव बेभिदामासिम। सम्यक्। अस्तु लिटि पश्यामः। ननु बेभिद्य इति ञन्तात् लुटितासि किं जायते बेभिद्य तास् डा इत्यपि आगमिष्यति खलु। इटि बेभिद्य
इता यलोपे अतोलोपे बे भिदिता इत्यत्र तासि परे लघुपदगुणः स्यात् एवं खलु इत्यतः आह अल्लोपस्य स्थानिवत्वात् इति एवं खलु नाम अतोलोपः इत्यनेन यः अकारः लुप्तः भवति तस्य स्थानिवत्वात् लघुपदगुणः न भवति निमित्ताभावात् तदेव उक्तं मूले अल्लोपस्य स्थानिवत्वान्नोपधः गुणः बे भिदिता इति सम्यक् रूपाणि वदामः बे भिदिता बे भिदितारौ बे भिदितारः बे भिदिता से बे भिदिता साथे बे भिदिता द्वे बे भिदिता है बे भिदिता स्वहे बे भिदिता स्महे लृटि बे भिदिष्यते बे भिदिष्येते बे भिदिष्यन्ते बे भिदिष्यसे बे भिदिष्येथे बे भिदिष्यध्वे बे भिदिष्ये बे भिदिष्यावहे बे भिदिष्यामहे लोटी बे भिद्यतां बे भिद्येतां बे भिद्यन्तां बे भिद्यस्व बे भिद्य बे भिद्येथां बे भिद्यध्वं बे भिद्यै बे भिद्यावहै बे भिद्यामहै लङि अवे भिद्यता अवे भिद्येताम् अवे भिद्यन्त अवे भिद्यथाः अवे भिद्यथाम् अवे भिद्यध्वम् अवे भिद्ये अवे भिद्यावहि अवे भिद्यामहि विधिनिङि बे भिद्येता बे भिद्येयातां बे भिद्येरन् बे भिद्येथाः बे भिद्येयातां बे भिद्येध्वम् बे भिद्येया बे भिद्येवहि बे भिद्येमहि आश्रितलिङि बे भिदिशिष्ट बे भिदिशीयास्तां बे भिदिशीरन् बे भिदिशिष्ठाः बे भिदिशीयास्थां बे भिदिशीध्वम् बे भिदिशीय बे भिदिशीवहि बे भिदिशीमहि लुङि अबे भिदिष्ट अबे भिदिषा ताम् अबे भिदिषत अबे भिदिष्ठाः अबे भिदिषाथाम् अबे भिदिष्ठम् अबे भिदिषि अबे भिदिष्वहि अबे भिदिष्महि लृङि अबे भिदिष्यत अबे भिदिष्येताम् अबे भिदिष्यन्त अबे भिदिष्यथाः अबे भिदिष्येथाम् अबे भिदिष्यध्वम् अबे भिदिष्ये अबे भिदिष्यावहे वहि अबे भिदिष्यामहि इति अत्र रूपाणि भवन्ति इदानीम् अग्रे यङ् विषयकः विशेषः कश्चन उच्यमानः वर्तते अर्थगतः विशेषः वर्तते अर्थगते सत्येव यङ् व्यवस्था काचित् उच्यमाना वर्तते तत्र नाम प्रकृते एव नाम अस्मिन् एव प्रकरणे यङ् विधायकं सूत्रम् अस्माभिः पठितं धातोरेकाचोहलादेः क्रियास्मिन् व्यवहारे यङ् साक्षात् ततः अग्रिमम् एव सूत्रम् अष्टाध्याय्याम् इदं भवति यदधुना कौमुदीकारेण पठ्यमानं वर्तते सूत्रञ्च एवम् अस्ति नित्यं कौटिल्ये गतौ इति इत्युच्यते तत्र नित्यम् इति प्रथमं पदं भवति प्रथमान्तं कौटिल्ये इति सप्तम्यन्तं कौटिल्य इत्येतस्य शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति गातौ इति सप्तम्यन्तं नाम इदमपि सप्तमीविभक्तेः एकवचनान्तं भवति व्याख्याता कथयति नित्यशब्दः एवार्थे एवार्थकः वर्तते अग्रे कथयति कौटिल्ये इत्यस्य उपरि द्रष्टव्यः नाम कौटिल्ये एवम् अन्वयः कर्तव्यः इति भावः
धातोरेकाचो हलादेः क्रियासमविहारे यङ् इत्यतः यङ् इत्यनुवर्तते। तदाह गत्यर्थात् कौटिल्ये एवेति। सूत्रार्थः द्रष्टव्यः। गत्यर्थकात् कौटिल्ये एव यङ् स्यात् न तु क्रियासमभिहारे इति। एवं खलु। इतः पूर्वमस्माभिः ये धातवः पठिताः ते गत्यर्थकाः नासन् खलु। भू, सूत्री, मूत्री, सूची, सूत्री, मूत्री, अट, अर्ति, ऊर्णु, एवं खलु। अतः गत्यर्थकात् चेत् यङ् तर्हि कौटिल्ये एव। व्याख्याता कथयति गत्यर्थवृत्तेर्धातोः कौटिल्ये द्योत्ये एव यङ् इत्यर्थः। नाम कुटिला गतिः इत्येतस्मिन् अर्थे एव। सा यादृशी गतिः तेन धातुना उच्यमानः वर्तते, तत्र कौटिल्यं स्यात्, कुटिलता स्यात् इति भावः। कुटिलतार्थे गम्यमाने एव यङ् प्रत्ययः भवेत्। एवं खलु। कथयति एव शब्दव्यवच्छेद्यमाह न तु क्रियासमविहारे इति। नाम तर्हि एव शब्देन कस्य व्यवच्छेदः क्रियते, कस्य निवृत्तिः क्रियते, कस्य निवारणं क्रियते इति चेत् क्रियासमविहारार्थस्य। नाम ततः क्रियासमविहारे अर्थे यङ् न भवति, परन्तु कौटिल्ये अर्थे एव अत्र यङ् भवति इति भावः। अग्रे कथयति शब्देन्दुशेखरे तु गत्यर्थेभ्यः क्रियासमविहारे यङ् अस्त्येवेति प्रपञ्चितम् इति। तत् कथं प्रपञ्चितं नाम भाष्यादि ग्रन्थानाम् आशयं पुरस्कृत्य अथवा प्रामाण्यं पुरस्कृत्य तत्र प्रपञ्चितं स्यात्। कथं प्रपञ्चितं तदर्थं तु शेखरग्रन्थे एव द्रष्टव्यः। अस्तु। कुटिलं व्रजति वा व्रज्यते इति तत्र एकम् उदाहरणम् उपस्थापितं। रूपाणि कथयामः। लटि वा व्रज्यते वा व्रज्येते वा व्रज्यन्ते वा व्रज्यसे वा व्रज्येथे वा व्रज्यध्वे वा व्रज्ये वा व्रज्यावहे वा व्रज्यामहे। लिटि तदेव आर्धधातुके परतः यस्य हलः इत्यादि व्यवस्था स्मर्तव्या। तत्रापि क्रीन् लिटि रूपाणि एवं भवन्ति। वाव्रजाञ्चक्रे वाव्रजाञ्चक्राते वाव्रजाञ्चक्रिरे वाव्रजाञ्चक्रिषे वाव्रजाञ्चक्राथे वाव्रजाञ्चक्रिड्वे वाव्रजाञ्चक्रे वाव्रजाञ्चक्रिवहे वाव्रजाञ्चक्रिमहे। भूलिटि वाव्रजां बभूव वाव्रजां बभूवधुः वाव्रजां बभूवुः वाव्रजां बभूविध वाव्रजां बभूवधुः वाव्रजां बभूव वाव्रजां बभूव वाव्रजां बभूविव वाव्रजां बभूविम। असिलिटि वाव्रजामास वाव्रजामासतुः वाव्रजामासुः वाव्रजामासिथ वाव्रजामासथुः वाव्रजामास वाव्रजामास वाव्रजामासिव वाव्रजामासिम। लुटि वाव्रजिता वाव्रजितारौ वाव्रजितारः वाव्रजितासे वाव्रजितासाथे वाव्रजिताध्वे वाव्रजिताहे वाव्रजितास्वहे वाव्रजितास्महे। लृटि वाव्रजिष्यते वाव्रजिष्येते वाव्रजिष्यन्ते वाव्रजिष्यसे वाव्रजिष्येथे वाव्रजिष्यध्वे वाव्रजिष्ये वाव्रजिष्यावहे वाव्रजिष्यामहे। लोटि वाव्रज्यतां वाव्रज्येतां वाव्रज्यन्तां वाव्रज्यस्व वाव्रज्येतां वाव्रज्यध्वं वाव्रज्यै वाव्रज्यावहै वाव्रज्यामहै। लङि अवाव्रज्यत अवाव्रज्येताम् अवाव्रज्यन्त अवाव्रज्यथाः अवाव्रज्येताम् अवाव्रज्यध्वम् अवाव्रज्ये अवाव्रज्यावहि अवाव्रज्यामहि। विधिलिङि
वा वृज्येत वा वृज्येयातां वा वृज्येरन् वा वृज्येथाः वा वृज्येयाथां वा वृज्येध्वं वा वृज्येय वा वृज्येवहि वा वृज्येमहि आशीर्लिङ्गे वा व्रजिषीष्ट वा व्रजिषीयास्तां वा व्रजिषीरन् वा व्रजिषीष्ठाः वा व्रजिषीयास्थां वा व्रजिषीध्वं वा व्रजिषीय वा व्रजिषीवहि वा व्रजिषीमहि लुङि अवा व्रजिष्ठ अवा व्रजिषाताम् अवा व्रजिषत अवा व्रजिष्ठाः अवा व्रजिषाथाम् अवा व्रजिध्वम् अवा व्रजिषि अवा व्रजिष्वहि अवा व्रजिष्महि लृङि अवा व्रजिष्यत अवा व्रजिष्येताम् अवा व्रजिष्यन्त अवा व्रजिष्यथाः अवा व्रजिष्येथाम् अवा व्रजिष्यध्वम् अवा व्रजिष्ये अवा व्रजिष्यावहि अवा व्रजिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे अग्रिमं सूत्रं पठ्यते। अष्टाध्याय्यामपि साक्षात् इदम् अव्यवहितम् अग्रिमं सूत्रं भवति। कस्मिंश्चित् अर्थविधाने एव यङः विधायकमिदं सूत्रं भवति। लूपसादाचारजापजाबहद्दाः दशगृभ्यो भावगर्हायाम् पुनः वदामि लूपसादाचारजापजाबहद्दाः दशगृभ्यो भावगर्हायाम् इति। लूपसादाचारजापजाबहदाः दशगृभ्यः इति प्रथमं पदं पञ्चमी विभक्तेः बहुवचनान्तं भवति। भावगर्हायाम् इति तु सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति लूप सादा चार जाप जापः दाः दश गृ येषां द्वन्द्वः यङित्यनुवर्तते। कुतः? धातोरेकाचो हलादेः क्रियासमविहारे यङ् इत्यतः। अग्रे कथयति भावो धात्वर्थः भावगर्हायाम् इति उच्यमानं वर्तते। तत्र भावः नाम का? भावः नाम धात्वर्थः। तदगता गर्हा भावगर्ह नाम भावगता गर्ह, गर्ह नाम निन्दा, भावगता गर्ह भावगर्ह भवति। नित्यम् इत्यनुवृत्तम् एवकारार्थकं नाम नित्यम् इत्यपि अनुवर्तते एवकारार्थकं। तदाह एभ्यः इत्यादि। तत्र कथितम् एभ्यः धात्वर्थग्रहायामेव यङ् स्यात् नान्यथा। एवं खलु? गर्हितं लुम्पति लोलुप्यते इति कथयति। तत्र लुप विमोहने इति धातुः पूर्वं पठितः एव अस्ति अस्माभिः। तत्र शेमुचादिनाम् इत्यनेन नुमि सति लुम्प इति जायते खलु। परन्तु सः तु सामान्यस्य लुपधातोः विशेषः। प्रकृते तु लुपसदचरजपजबहदः दशगृभ्यो भावग्रहायाम् इत्यनेन गर्हायामेव नाम भावग्रहायामेव यङ् प्रत्ययः इति विशेषः। लुपया लुप्लुपया लुलुपया लोलुपया लोलुप्या इति यङन्तः धातुः अत्र सिद्धो भवति। अस्य रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अद्यतनपाठस्तु तावत् अत्रैव अस्माभिः उपसंह्रियते। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुः विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते यङ् प्रकरणस्यास्य अस्माकं क्रमे एषः
द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।